जय गुरुजी। अथ श्री शिव महापुराणे पंचम्या उमा संहिता अथैकादशोऽध्यायः। व्यास उवाच। कृतपापा नरायान्ति दुःखेन महतान्विता यममार्गे सुखं यैश्च तान् धर्मान् वद मे प्रभो। सनत्कुमार उवाच। अवश्यं हि कृतं कर्म भोक्तव्यमविचारत शुभाशुभमथो वक्ष्ये तान् दमन् सुखदायकान्। अत्र ये शुभकर्माण सौम्यचित्ता दयान्विता सुखेन ते नरायान्ति यममार्गभयावहं। यः प्रदद्याद्विजेन्द्रान् उमामुपानत्काष्ठपादुके सनरोष्वेन महता सुखं याति यमालयम्। छत्रदानेन गच्छन्ति यथा छत्रेण देहिनः शिबिकाया प्रदानेन सरथेन सुखं व्रजेत्। शय्यासनप्रदानेन सुखं याति सुविश्रमम्। आरामच्छायाकर्तारो मार्गे वा वृक्षरोपका व्रजन्ति यमलोकं त आतपेऽपि गतक्लमा। यान्ति पुष्पकयानेन पुष्पारामकरा नरा देवायतनकर्तार क्रीडन्ति च गृहोदरे। कतरिश्च तथा ये च यतीनामाश्रमस्य च अनाथमङ्गपानां तु क्रीडन्ति च गृहोदरे। देवाग्निगुरुविप्राणां मातापित्रोश्च पूजका पूज्यमाना नरायान्ति कामगेन यथा सुखं। द्योतयन्तो दिशः सर्वा यान्ति दीपप्रदायिनः प्रतिश्रयप्रदानेन सुखं यान्ति निरामया। विश्राम्यमाण गच्छन्ति गुरुशुश्रूषका नरा आतोद्य विप्रदातार सुखयान्ति स्वके गृहे। सर्वकामस्मृद्वेन पथा गच्छन्ति गोप्रदा अत्र दत्तान्नपानानि तान्याप्नोति नरपथि। पादशौचप्रदानेन सजलेन पथा व्रजेत्। पादाभ्यङ्गं च य कुर्यात् स्वपृष्ठेन गच्छति। पादशौचं तथाभ्यङ्गं दीपमन्नं प्रतिश्रयम्। यो ददाति सदा व्यास नोपसर्पति तं यम। हेमरत्नप्रदानेन याति दुर्गाणि निस्तरन्। रौप्यानहृत्प्रदानेन यमलोकं सुखेन स। इत्येवमादिभिर्दाने सुखं यान्ति यमालयम्। स्वर्गे तु विविधान् भोगान् प्राप्नुवन्ति सदा नरा। सर्वेषामेव दानानाम् अन्नदानं परं स्मृतं। सद्यः प्रीतिकरं हृदयं बलबुद्धिविवर्धनं। नान्नदानसमं दानं विद्यते मुनिसत्तम। अन्नाद्भवन्ति भूतानि तदभावे म्रियन्ति च। रक्तं मासं वसा शुक्रं क्रमादन्नाप्रवर्धते। शुक्राद्भवन्ति भूतानि तस्मादन्नमयं जगत्। हेमरत्नाश्च नागेन्द्रे नारीस्रकचन्दनादिभिः समस्तैरपि सम्प्राप्तेन नरं मन्ति बुभुक्षिता। गर्भस्था जायमानाश्च बालवृद्धाश्च मध्यमा आहारमभिकाङ्क्षन्ति देवदानवराक्षसा। क्षुधानि शेषरोगाणां व्याधिश्रेष्ठतमस्मृत। स चान्नौषधिलेपेन नश्यतिह न संशय। नास्ति क्षुधा समं दुःखं नास्ति रोगक्षुधा समम्।
नास्त्यरोगा समं सौख्यं नास्ति क्रोध समो रिपुः। अतएव महत्पुण्यम् अन्नदाने प्रकीर्तितं तथा क्षुधाग्निना तप्ता ह्रियन्ते सर्वदेहिनः। अन्नदः प्राणदः प्रोक्तः प्राणदश्वापि सर्वदा तस्मादन्नप्रदानेन सर्वदानफलं लभेत्। यस्यान्नपानपुष्टाङ्ग कुरुते पुष्यसञ्चयम् अन्नप्रदातुस्तस्यार्थ कर्तुष्वार्थ न संशय। त्रैलोक्ये यानि रत्नानि भोगस्त्रीवाहनानि च अन्नदानप्रद सर्वं महासूत्र च तल्लभेत्। धर्मार्थकाममोक्षाणां देहपरमसाधनं तस्मादन्नेन पानेन पालयेत् देहमात्मनः। अन्नमेव प्रशंसन्ति सर्वमन्ने प्रतिष्ठितम् अन्नेन सदृशं दानं न भूतं न भविष्यति। अन्नेन धार्यते सर्वं विश्वं जगदिदं मुने। अन्नमूर्जस्करं भूतिरिच्छता विदधाति निदिष्टेशं यो दद्यादन्नमर्थिने। ब्राह्मणायार्थरूपाय पारलौकिकमात्मनः अर्चये द्रुतिमन्विष्यन् काले द्विजमुपस्थितं श्रान्तमध्वनिवृत्त्यर्थं गृहस्थो गृहमागतम्। अन्नदः पूजयेद्व्यास सुशीलस्तु विमस्तर। क्रोधमुत्पत्तितं हित्वा दिवि चेह महत्सुखं नाभिनन्देदधिगतं न प्रणुद्यात् कथञ्चन। अपि स्वपाके शूनि वा अन्नदानं प्रणश्यति। श्रान्ताया दृष्टपूर्वाय यन्नमध्वनिवर्तते। यो ददाद परिक्लिष्ट स समृद्धिमवाप्नुयात्। पितॄन् देवास्तथा विप्रान् तिथिश्च महामुने। यो नरः प्रीणयत्यत्रे तस्य पुण्यफलं महत्। अन्नपानं च शूद्रेऽपि ब्राह्मणे च विशिष्यते। न पृच्छेद्रोत्रचरणं स्वाध्यायं देशमेव च। भिक्षितो ब्राह्मणेनेह दद्यादन्नं च यः पुमान् स यानि परं स्वर्गं यावदाभूतसम्प्लवम्। अन्नदस्य च वृक्षाश्च सर्वकामफलान्विता भवन्ति यथा विप्रा हर्षयुक्तास्त्रिविष्टपे। अन्नदानेन ये लोका स्वर्गे विरचिता मुने। अन्नदातुं महादिव्यस्तच्छुश्रुष्व महामुने। भवनानि प्रकाशन्ते दिवि तेषां महात्मनां। नानासंस्थानरूपाणि नानाकामान्वितानि च। सर्वकामफलाश्वापि वृक्षा भुवनसंस्थिता। हेमवाप्य शुभाकूपा दीर्घिकाश्चैव सर्वशः। घोषयन्ति च पानानि शुभान्यथ सहस्रशः। भक्ष्यभोज्यमया शैला वासांस्याभरणानि च। क्षीरं स्रवन्त्य सरितस्तथैवाज्यस्य पर्वता। प्रासादा पाण्डुराभासा शय्याश्च कनकोज्ज्वला। तानन्नदाश्च गच्छन्ति तस्मादन्नप्रदो भवेत्। यदिच्छेदात्मनो भव्यम् अमः लोके परन्न च। एते लोका पुण्यकृताम् अन्नदानं महाप्रभा। स्मादन्नं विशेषेण
दातव्यं मानवै ध्रुवम्। अन्न प्रजापति साक्षात् अन्न विष्णु स्वयं हर। तस्मादन्न समं दानं न भूतं न भविष्यति। कृत्वापि सुमहत्पापं यः पश्चादन्नदो भवेत्। विमुक्त सर्वपापेभ्यो स्वर्गलोकं च गच्छति। अन्नपानाश्वगोवस्त्रशय्याच्छत्रासनानि च प्रेतलोके प्रशस्तानि दानान्यष्टो विशेषत। एवं दानविशेषेण धर्मराज पुरं नर। यस्माद्याति विमानेन तस्मादानं समाचरेत्। एतदाख्यानमनद्धर्मन् दानप्रभावत अन्नदानप्रभावत। य पठेत् पाठयेदन्यान् स समृद्धः प्रजायते। शृणुयाश्रावयेच्छाद्रे ब्राह्मणान्यो महामुने। अक्षय्यमन्नदानं च पितॄणामुप्रतिष्ठति। इति श्री शिव महापुराणे पंचम्यां संहितायां अन्नदान महात्म्य वर्णनम नामैकादशोऽध्यायः। जय गुरुजी।